नमस्कार दोस्तों, आज हम इस वीडियो पर विजय वसंत महाराज जी ने पावरफुल मंत्र बताया है। ये मंत्र आप परीक्षा के वक्त इंटरव्यू जाते समय आपको बस सुनना है, जिससे आपकी मनोकामनाएं पूर्ण होंगी। आप जिसे भी इंटरव्यू अथवा परीक्षा के लिए जा रहे हैं, उसके समय पहले आपको ये मंत्र बस फ़ोन पर चला देना है और पूरा 108 बार सुनना है। इसका इतना परिणाम अच्छा है कि आप जिस भी परीक्षा या इंटरव्यू को जा रहे हैं, उसकी अधिक सफलता आपको मिलेगी, यश प्राप्त होगा। इसे आपको बस फ़ोन पर चला देना है और सुनना है। ये मंत्र आप अपने काम करते हुए सुनोगा तो भी चलेगा। इसे बस हर दिन सुनना है। ये अत्यंत पावरफुल मंत्र है। इस मंत्र से सरस्वती माता खुश और प्रसन्न होती है और अपने जो भी ग्रह बिगड़े हुए हैं उनका बुरा असर आप पर नहीं होगा। इसलिए ये मंत्र जरूर सुनिए। चलो तो मंत्र को शुरुआत करते हैं। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्य पादां देवीं त्रिलोक जननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेंद्र रुद्र कमलेश दिनेश चंद्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां। ब्रह्मेन्द्र रुद्र कमलेश दिनेश चन्द्र सांख्येय समाज मुखार्चित दिव्यपादां देवीं त्रिलोकजननीं त्रिगुणस्वरूपां ध्यायामि नीलचिकुरां तलिनागपुञ्जां।